मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्त मुक्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इववक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं त्रिपुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुराय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इववक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं त्रिपुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विरसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इववक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं त्रिपुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोत्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोत्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुसुण्ढाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम्। वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरद्गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्।